शाय नमः नारद उवाच प्रणम्य शिरसा देवम् गौरीपुत्रम् विनायकम् भक्तावासं स्मरी नित्यम् मायुः कामार्थसिद्धैः एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरम् पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रम् वर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैता नामानि त्रिसन्ध्यं यः पठि नरः न च विघ्नभयम् तस्य सर्वसिद्धीकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धन पुत्रार्थी लभते पुत्रां ी लभते गतिम् जपेत् गणपतिस्तोत्रम् षड्भैर्मासैफलं लभे संवत्सरेण सिद्धिं च लभते नात्र संशयः पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादता इति श्रीनारदपुराणि सङ्कष्टनाशनो नाम श्रीगणेशस्तु 자 <목소리> <목소리>